ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतयानो रुद्रमृडया। ॐ नमो भगवते रुद्राय। नमः ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ सिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाविनस्सि यतागुं रयिः सशतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्येन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः।
कालाभ्रभ्रवराञ्जनद्युतिनिवं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पपुरोतकपालसुक्तिसकलव्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो उन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणरसंसक्तकर्णोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वेतिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः शिखायै नमः अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधुर्धुरो न सतु नुसद्वरसदृतसब्जोमसदभ्या गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानुर्त्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्थोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षसितेषुधे निशीर्यशिल्याणां मुखा शिवो नः सुमना भवा मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपस्थिताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः
नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः ये तीर्थानि प्रसरन्ति सुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यः नमः अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रदखारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुक्कपद्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आवुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमा नाभ्यै नमः मीडिष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहीं कट्यै नमः ये भूतानामधिपतयो विशिखासक्तपद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विद्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सशिरा जातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवत तधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टसि सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारधेन रक्षोहा मित्रागुम् अपबाधमानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पथां पथिरक्षय ऐलभृता युयुधः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अससत्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो
प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोज्यां याश्च ते हस्त इषवः पराता भगवो वपाम् अस्त्राय पटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ओं मूर्ध्न्ये नमः नम नासिकायै नमः ओं ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्भ्यां नमः अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्ये नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री चन्द्रः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभि नमः हंसीं तज्जनेभ्य नमः हंसो मध्यमाभ्य नमः हंसैम् अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरुष्ठाभ्या नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटो हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटो हंसहस्त्राय पटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ओं भूर्भुवस्सुवः ॐ त्रातारमिन्द्रपवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेनुशक्रं पुरोहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमसोऽशुशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत्। ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवस्सुवः ॐ सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामाम्। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय भं ॐ निवृत्तिदिग्भागे निवृतये नमः। ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोदृशगुं समान आयुप्रमोषीः।
ఓం నమో భగవతే రుద్రాయ గం ఓం పశ్చిమదిగ్భాగే వరుణాయ నమః ఓం భూర్భువస్సువః ఓం వం ఆనో నియుద్భిశ్యతినిభిరధ్వరం సహస్రనేభిరుపయాహి యజ్ఞం వాయో అస్మిన్ హవిషిమాదయస్వ యూయం పాత స్వస్తిభిः సదా నః ఓం నమో భగవతే రుద్రాయ వం ఓం వాయవదిగ్భాగే వాయవే నమః ఓం భూర్భువస్సువః ఓం తేం వయగుం సోమౌ వ్రతే తవ మనస్తనోషు బిభ్రతః ప్రజావంతో అశీమహి ఇంద్రాణి దేవీ సుభగా సుపత్నీ ఓం నమో భగవతే రుద్రాయ తేం ఓం ఉత్తరదిగ్భాగే కుబేరాయ నమః ఓం భూర్భువస్సువః ఓం రుం తమీశ ఆనంజగతస్తస్తు షష్పతిం ధియం జన్మమవసే హూమయే వయం పూషానో యథా వేదసామసద్రుధే రక్షితా పౌరదబ్దస్వస్తయే ఓం నమో భగవతే రుద్రాయ రుం ఓం ఈశానదిగ్భాగే ఈశానాయ నమః ఓం భూర్భువస్సువః ఓం ద్రాం అస్మే రుద్రామేహనా పర్వతాసో ఉత్రహత్యే వరహూతౌ షజోషాః యస్ సంసతే స్తువతే ధాయి వజ్ర ఇంద్రజ్యేష్ఠా అస్మాం అవంతు దేవాః ఓం నమో భగవతే రుద్రాయ ద్రాం ఓం ఊర్ధ్వదిగ్భాగే ఆకాశాయ నమః ఓం భూర్భువస్సువః ఓం యం స్యోనా పృథివీ భవానృక్షరా నివేశనీ యచ్చానః శర్మ సప్రదాః ఓం నమో భగవతే రుద్రాయ యం ఓం అధోదిగ్భాగే పృథివ్యై నమః ఓం భూర్భువస్సువః ఓం ఓం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ త్రాతారమింద్రపవితారమింద్రగుం హవే హవే సుహవగుం సోరమింద్రం ఉవేణుచక్రం పురుహూతమింద్రగ్గుస్వస్తి నో మఘవాదాత్వింద్రః నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ ఓం ఓం పూర్వదిగ్భాగే లలాటస్థానే ఇంద్రాయ నమః ఓం భూర్భువస్సువః ఓం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ త్వన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేడో వయాశేష్ఠాః యజిష్టో వన్నితమస్సోషుషాణో విశ్వాద్వే సాగుంసి ప్రముగ్ధ్యస్మతో నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ నం ఓం ఆగ్నేయదిగ్భాగే నేత్రస్థానే అగ్నయే నమః ఓం భూర్భువస్సువః ఓం ఓం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ సుగంధ పంథామభయం కృణోతు యస్మిన్నక్షత్రే యమయేతి రాజా యస్మిన్నేనమభ్యషించంత దేవాః తదస్య చిత్రగుం హవిషాయ జామా నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ ఓం ఓం దక్షిణదిగ్భాగే కర్ణస్థానే యమాయ నమః ఓం భూర్భువస్సువః ఓం భం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ అసున్వంతమయజమానమిచ్చస్తేన స్యేత్యాంతస్కరస్యాన్వేషీం అన్యమస్మదిచ్చ సాతయిత్యా నమో దేవిరుతే తుభ్యమస్తు నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ భం ఓం నిరుదిగ్భాగే ముఖస్థానే నిరుతయే నమః ఓం భూర్భువస్సువః ఓం గం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ తత్వాయామి బ్రహ్మణా వందమానస్తదా స ఆస్తే యజమానో హవిర్భిః అహేడమానో వరుణేహ బోధృసగుం సమాన ఆయు ప్రమోషీః నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ గం ఓం పశ్చిమదిగ్భాగే బాహుస్థానే వరుణాయ నమః
ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भिस्यतिनीभिरद्भरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व यूयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नीं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्रुधे रक्षिता परदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो उत्तरहत्ये बरहूतौ शजोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरसस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उशिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसि दुवस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय
ॐ भूर्भुवस्वरो मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ ॐ चन्द्यूरसिमार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ ऋं सम्राडसि कृचानु रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरों बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ ॐ परिषद्योऽसि वो मानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरो मृतयस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ यें पृथक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्वरों कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ वृतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरो मूरुस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ ब्रह्मज्योतिरसितुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरों जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ अजो ओस्येकपात्रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्वः ॐ अहिरसि बुध्नुयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरों पादस्थाने रुद्राय नमः ॐ भूर्भुवस्वः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनोज्योतिर्षदामार्जं विच्छिन्नै यज्ञगुं समिमं ददातु या यष्टा वससो निमुचश्चताः सन्दधामि हविषावृतेन गुह्याय नमः अवो ओद्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासं यः वा इव प्रवयामुज्जिहाना प्रपाणवस्य स्रतेनाकमच्चा नाभ्यै नमः अग्निर्मूर्धा दिवक्ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सजिन्वतीं हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदिधिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं दददभ्यावृस्वा शिरसे नमः ब्रह्मा आत्मन्वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्यत्यामन्त्रयता तस्मै दशमगुं हूतप्रत्यशृणोतु स दशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः
आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै षष्ठगं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मानुहैनागुश्चतुर्हूतार इत्याचक्षते तस्मा आशुश्रूषपुत्रानागुं हृदयतमः नेदिष्टो हृदयतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरायतो वाचा मनसा चारुयन्ति यः संयुतमनुसयन्ति प्राणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नर्ते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुशारदिरस्वानि वयन्मनुष्यान्ने नीयतेभिसुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् रुचः सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्श्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरै यज्ञस्य गुह्यन्नवनवमाय्यं दश पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्म सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु एकां ये पञ्चादशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकास्तगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनस्सिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी
ऋग्युस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवुत विश्वतस्पातु सम्बाहुभ्यान्नमति सम्पतत्रयद्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिचः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुत मानो अर्भकं मानवुक्षन्तमुत मानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीशस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येष्रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते पशितै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीघुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु यैदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भुवं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽध्वुदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानशने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिष्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयद्मस्य रद्दविः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवाय यज्ञं तन्वाणाः अपद्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां
साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके शोभया ततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य अद्वैस्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्नु यदास्ते धाता प्रस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा अद्भ्यः सम्भूतपृथिव्यैर्साच्च विश्वकर्मणः संवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमायाणमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषट् आशुशिशानो वृषभो न युग्मो घनाघनः क्षोभनर्षर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जुष्टुना युत्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयतसः सहद्वै युधो नरहिषुहस्तेन वृष्णा सहिषुहस्तैः सरिसङ्गिभिर्वसी सग्गुस्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसि स्वमपा बाहुषद्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रभञ्जन् सेना आप्रवृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसा यमगुं स जाता अणुवीरयद्वमिन्द्रगुं सखायोऽनुसगुं रबद्भं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रदमातिष्ठ गोवितु अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्यवनपृतनाशालयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानामरुतागुं स्यद्दवुग्रम् महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्थातुम् अस्माकमिन्द्रः समृतेषु ध्वजे स्वस्माकय्या इषवस्था जयन्तु
अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्युः मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान् युद्रधानान् जयतामेतु घोषः उपप्रेत जयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वश्शर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्म सगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्वं यदप्रतिरदं द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दश अक्षरा विराज्येमौ लोको विद्रुता वनयोर्लोकयोर्विधृत्या अधो दश अक्षरा विराडन्नम् विराज्येवान्नाद्ये प्रतितिष्ठत्यस दिववा अन्तरिक्षमन्तरिक्षमिवाग्निध्रमाग्निध्रे ओं नमो भगवते रुद्राय आशुशिशानो अप्रतिरथं कवचायहुम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्थ आकुस्ते रुद्रपशुस्तञ्जुषस्त्वैषते रुद्रभागः सहस्वस्राम्बिकया तञ्जुजस्व भेषजङ्गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगं सुभेषजय्यता सती सुगम्मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवं त्रयम्बकं यदानः श्रेयसकरद्यदानो वश्यसकरद्यदानः पशुमतकरद्यदानो व्यवसाययातु त्रयम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवतत धन्वापि नाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपतिं जाता एव प्रजा रुद्रान्निर्वदयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रान्निर्वदयते एककपाला भवन्ति एकधैव रुद्रन्निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रन्निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेध्यं द्विष्यात् यमेव द्वेष्ठी तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहूति एष वा अग्निना षड्विशो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रन्निर्वदयते एष ते रुद्रभागः सहस्वस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसा तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सह शमयति भेषजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अवाम्बरुद्रमदिमहीत्याह आशिषमेवैतामास आस्ते त्रयम्बकैयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लिप्सन्ते मूते कृत्वा सजन्ति यथा जनय्यते वसङ्करोति तादृगेव ततो
एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चुरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहत् पिबतु सोम्यं मद्वायुर्ददद्यज्ञपताव विहृतम् वातजूतो यो अभिरक्षति तित्मना प्रजापुपोष पुरुषो विराजति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विदतः पासिनुत्मना आवो राजानरुद्वमम् आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निससादाय जीयानुपस्थे मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुराघा सुरभिर्वसानो भद्रामकर्देववीत् देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्यो अक्यदा रोदसी भानुनाभात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधिरे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा सुक्षितय पृथक् अग्ने कामाय ये मिरे अस्यामतं काममग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्याम वाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठैयविष्ठभारताग्ने द्युमन्तमाभरां वसो पुरुस्पृहगुं रजिं सस्वितानस्तन्यतो रोचनस्था अजरेभिर्नाणदद्विर्यविष्टः यः पावकः पुरुतमः पुरूणि प्रदूर्नियग्निरनुयाति बर्वन्नो आयुस्ते विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुद्ध अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यते जातवेदो विशर्षणे अग्ने जनामि सृष्टितिं देवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सुर्मणा अजस्रमिन्दानयेनञ्जरते स्वाधीं सुजिप्पावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवृव्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिं तेज आनुः शुचिरेतो निशक्त्यं द्यौरभीके अग्निस्यर्दमणवद्यैयुवानग्गुस्वादयं जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नृतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वाशिक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेर्वृक्षेक्षेष्यन्तः अग्न आयोगंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुना अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयि
अग्ने पावकरोचिषा मन्द्रया देवजिह्वयाम् आदेवान् वक्षि यक्षिषां सनः पावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रतमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ये रते तव ज्योतिगुष्यच्छयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृष्ठ ईशिषे त्वं वातैररुणैर्यासि शङ्गयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयाः तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदश अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयोविगुंसेषु श्रयध्वं त्रयोविगुंसा चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रयध्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मानवुत्तरसत्त्वानः यत्कामयिदं जुहोमि तन्मे समृध्यताम् वयज्ञस्यामपतयोरयीनाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रीयम् इति अस्त्राय पटो ॐ भूर्भुवस्वरोमिति दिग्बन्धः हगुंसः सुशिषद्वसुरन्तरिक्षसद्दोता वेदिशततिधिर्धिरो न सतो नु सद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमकुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वस्थारूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातप्रतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां पुरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवहां सबुद्ध्या उपमा अस्य विष्टा सतश्च योनिमशतश्च विवहां दृष्ट्या नमः ॐ महिध्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतु सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेद शत्रूणो वचसा नमः ॐ अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्या नमः
ॐ याते अग्ने रुद्रया तनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वरिशिष्ठा गह्वरेष्ठोऽग्रं वचो अपावदीं त्वेषं वचो अपावदीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सेदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहं त्वेनाराजन् हविषा मादयस्व करणाभ्या नमः वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्गमुच्यते वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्गमुच्यते वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्गमुच्यते।